श्री गणेश श्रीगणेशपञ्चषन्नामस्तोत्र गणेशो गणनाथश्च हेरम्भो गिरिजात्मजः नंदनो वीरा देवराजो गजाननः लम्बोदरो विघ्नराजो योगी एकदन्तो अग्रपूजश्चतुर्बाहुर्येकदन्तो एक लिपीश्वरः व्याघ्रचर्माम्बरो धीरः सदा मङ्गलरूपवान् शुक्लास्यो मूशिकारोही केवलो मोक्षदायकः पद्मी दन्तकरो दन्ती वैष्णवः परमार्थदृक् पञ्चपाणिः पञ्चवक्त्रः शिवः हरिगाता नृत्यकारी शिवपुत्रः स्रवन्मदः आनन्दान्दोलितमनः शैव धर्मो धनेश्वरः अनन्तो जगदाधारः शशिसूर्यविलोचनः समुद्रपाता दिव्यरूपो वारिनाथो जयश्च विजयस्तथा नामान्येतानि पञ्चाशद् गणेशस्य पठेन्नरः यात्रायां पूजने दाने श्राद्धे गङ्गावगाहने पुत्रादिमङ्गले कार्ये प्रत्यहञ्च त्रिसन्ध्यकम् शृणुयाद्यः भक्तियुक्तो विघ्नास्तस्य विमूर्च्छितः प्रत्यहं मङ्गलं तस्य धनपुत्रादिसम्भवम् इष्टदेवमहाभक्तिदायकं वाञ्छितार्थदम् इति श्रीगणेशपञ्चषन्नामस्तोऽत्र सम्पूर्णम्